ओं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे एकविंशतितमः पाठः गतपाठः प्रवृत्तः। तत्र एकविंशे अस्मिन् पाठे आदौ तावत् अस्माभिः सम्प्रदानसंज्ञाविधायकं सूत्रं कर्मणा यमभिप्रैति स सम्प्रदानम् इति पठितम्। तत्र उक्तं यत् दानस्य कर्मणा यम् अभिप्रैति सः सम्प्रदानसंज्ञः स्यात् इति। ततः सम्प्रदाने चतुर्थी विभक्तिः भवति इत्येतदर्थं चतुर्थी सम्प्रदाने इति सूत्रम् अस्माभिः पठितम्। तत्र विप्रायगान् ददाति इति उदाहरणम् अस्माभिः दृष्टम्। अत्र विप्रः सम्प्रदानं भवति, सम्प्रदाने च चतुर्थी विभक्तिः भवति, चतुर्थ्यर्थः अत्र सम्प्रदानं भवति। ततः अनभिहिते इति अत्र अनुवर्तते एव। अतः दीयते अस्मै दानीयः विप्रः इत्यत्र दाधातोः अनीयर् इति प्रत्ययः सम्प्रदानार्थे विहितः वर्तते। तथापि अत्र चतुर्थी विभक्तिः नास्ति, अनीयरा सम्प्रदानस्य उक्तत्वात् इति पठितम्। ततः अत्र वार्तिकं पठितं, क्रियया यमभिप्रैति सोऽपि सम्प्रदानं। नाम कर्मणा यमभिप्रैति तत्तु सम्प्रदानं भवत्येव, परन्तु क्रियया यमभिप्रैति सोऽपि सम्प्रदानं भवति इति तत्र पत्ये शेते इति उदाहरणं पठितं। पतिम् उद्दिश्य शेते इति तत्र अर्थः दृष्टः। शयनक्रिया अत्र वर्तते, शयनक्रियया पतिम् अभिप्रैति का भार्या, अतः पतिः सम्प्रदानसंज्ञकः अत्र सम्पद्यते। तदनन्तरं कर्मणः करणसंज्ञा सम्प्रदानस्य च कर्मसंज्ञा इति वार्तिकं पठितम्। अस्य वार्तिकस्य क्वचित् यजेः कर्मणः कर्मसंज्ञा, यजेः कर्मणः करणसंज्ञा, सम्प्रदानस्य कर्मसंज्ञा इत्यपि दृश्यते। सम्यक् तत्र पशुना रुद्रं यजते इति उदाहरणं दृष्टं। पशुं रुद्राय ददाति इति तस्य अर्थः दृष्टः। पशुः कर्म भवति, तस्य करणसंज्ञा एतेन विधीयते, रुद्रः सम्प्रदानं भवति, तस्य कर्मसंज्ञा एतेन वार्तिकेन विधीयते। यदि कर्म सम्प्रदानं च एकस्मिन्नेव वाक्ये उपस्थितं भवति तर्हि एकक्रियानिरूपितमेव च यदि भवति तर्हि सम्यक्। ततः सूत्रम् अस्माभिः पठितं पठ्यमानं च वर्तते, रुच्यर्थानां प्रीयमाणः इति। तस्य अर्थः तत्र दृष्टः। रुच्यर्थानां धातूनां प्रयोगे प्रीयमाणः अर्थः सम्प्रदानं स्यात्, तस्य सम्प्रदानम् इति संज्ञा भवति इति पठितम्। तत्र उदाहृतं हरये रोचते भक्तिः इति। तत्र प्रीयमाणः हरिः भवति, रुच्यर्थकः धातुः रुच् इति अस्ति एव। भक्तिः तु अत्र कर्तृत्वं भजते। तत्र भक्तिगतव्यापारप्रयोज्य प्रीत्याश्रयत्वात् हरेः कर्मत्वं प्राप्तं भवति, कर्मत्वं तु नापेक्षितम् इति कृत्वा तस्य अपवादः एषः अत्र आरभ्यते। अतः प्रकृते सम्प्रदानत्वमेव भवति इति।
हरये रोचते भक्तिः। सम्यक्। अत्रैव केचन विशेषाः अस्माभिः अग्रे पठनीयाः वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। प्रीयमाण इति समवायेन प्रीत्याश्रय इत्यर्थः। हरये रोचते भक्तिरिति भक्तिः स्वविषयां प्रीतिं हरौ जनयति इत्यर्थः। भक्तिगतव्यापारप्रयोज्य प्रीत्याशयत्वात् हरेः कर्मत्वं प्राप्तं तदपवादोऽयम् इत्युक्तम्। समीचीनम्। इति कश्चन विशेषः तत्र पठितः। अधुना तावत् एवं विशेषः गते पाठे सम्पन्नः। अयम् एकविंशतितमः पाठः कारकप्रकरणस्य अस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् 22तमः पाठः अस्य प्रकरणस्य अस्माकं क्रमे आरब्धो भवति। तत्र व्याख्याता किं कथयति इति अस्ति द्रष्टव्यं। कथयति नन्वेवं सति हरिः भक्तिम् अभिलषति इत्यत्रापि भक्तेः प्रीतिविषयत्वात् सम्प्रदानत्वं स्यात् इत्यत आह। कश्चन प्रयोगः किं हरिः भक्तिम् अभिलषति इति। यतोहि तत्र रुच दीप्तौ अभिप्रीतौ च इत्युक्तं खलु। अतः तत्र अयमपि रुच्यर्थकत्वं भजते खलु। किम् अभिलषति इति धातुः। अतः कुतः न अत्रापि तद् भक्तेः प्रीतिविषयत्वं वर्तते। अतः भक्तेः प्रीतिविषयत्वात् सम्प्रदानत्वं स्यात्। किं हरिः भक्तिम् अभिलषति। भक्तेः प्रीतिविषयत्वात् सम्प्रदानत्वं स्यात्। कस्य सम्प्रदानत्वं स्यात्? भक्तेः सम्प्रदानत्वं स्यात्। भक्तिः प्रीतिविषयभूतः वर्तते खलु। वा प्रीतिविषयात् प्रीत्याश्रयत्वात् प्रीत्याश्रयत्वं वा इति वक्तव्यम्। एवं खलु। अतः तत्र उच्यते अन्यकर्तृकः अभिलाषः रुचिः इति। वस्तुतः अत्र रुचिः का अस्ति? रुच्या अत्र किं ग्राह्यं? रुच्यर्थानां प्रीयमाणः इत्युच्यते खलु। रुचिः अर्थः येषां। रुचिः नाम का इति अत्र सः विषयः स्पष्टीकर्तव्यः। अन्यकर्तृक अभिलाषः नाम अन्यो नाम प्रीयमाणात् अन्यः यः कश्चन वर्तते तत्कर्तृकः नाम प्रीयमाणः यः वर्तते तस्मात् भिन्नः यः वर्तते। नाम प्रीयमाणात् भिन्नः वर्तते कर्ता यस्य सः अन्यकर्तृकः इति। एतादृशी अभिलाषा अत्र रुचिः इति अवगन्तव्यम् इत्युच्यते। अन्यकर्तृकोऽभिलाषो रुचिः इति। कथयति समवायेन प्रीत्याश्रयापेक्षया यद् अन्यत् तत्कर्तृकः अभिलाषः रुचधात्वर्थः। एवं खलु। समवायेन प्रीत्याश्रयापेक्षया यद्यन्यत् यत् अन्यत् नाम यत् अन्यत् किमपि वर्तते तत् कर्तृकः अभिलाषः नाम तेन कर्त्रा सः कर्ता अभिलाषः तत्कर्तृकाभिलाषः नाम सः अभिलाषः तत्कर्तृकः स्यात्। सः कर्ता यस्य तत्कर्तृकम्
सः तत्कर्तृकः, सः कः अभिलाषः। रुचधातोः अर्थः नाम रुच इति धातोः अर्थो भवति इति भावः, धातोः अर्थः भवति। एवं खलु। अग्रे कथयति, प्रीत्याश्रयकर्तृकः किञ्चिद्विषयकः इच्छाविशेषः अभिलाषः, नाम अभिलाषो नाम कः इति कथयन् अस्ति। प्रीत्याश्रयकर्तृकः, प्रीत्याश्रयः कर्ता यस्य, प्रीत्याश्रयकर्तृकः तद् किञ्चित् विषयकः, कश्चन तत्र विषयः स्यात्। इच्छाविशेषः अभिलाषः, नाम इच्छाविशेषः अभिलाषः उच्यते। कथयति, तथा च अभिलषते रुच्यर्थकत्वाभाव, अभिलषतेः इति तत्र रोरि इत्यनेन लोपः जातः वर्तते। अभिलषतेः रुच्यर्थकत्वाभावात् तद्योगे सम्प्रदानत्वं, न तद्योगे सम्प्रदानत्वं। नाम अभिउपसर्गपूर्वकलषधातुः यः वर्तते तस्य रुच्यर्थकत्वं नास्ति, रुच्यर्थकत्वाभावात् न तद्योगे सम्प्रदानं, तद्योगे सम्प्रदानत्वं न भवति इति तद् प्रतिपादयति। कथं, प्रकृते च प्रीत्याश्रयः हरिः, तदपेक्षया यद् अन्यत् भक्तिः, एवं खलु। हरिः भक्तिम् अभिलषति, एवं खलु। प्रकृते च प्रीत्याश्रयः हरिः, तदपेक्षया यदन्यत् भक्तिः, नाम भक्तिः वर्तते तदपेक्षया अन्यः। तत्कर्तृका एव प्रीतिः रुच्यर्थयोगः, नाम तत्कर्तृका एव प्रीतिः अत्र रुच्यर्थयोगः भवति इति भावः। अतः हरिः भक्तिम् अभिलषति इत्यादिषु भक्तेः प्रीतिविषयत्वात् सम्प्रदानत्वं न भवति इति तत्र उच्यते। अन्यथा हरिः भक्तये अभिलषति इति किमपि अनिष्टं रूपं भवति स्म इत्युच्यते। एवं खलु। अतः अन्यकर्तृकः अभिलाषः अत्र रुचिः भवति। मानवः इत्यस्ति। मानवः एषः विषयः अत्र जागरूकतया अवगन्तव्यः। अग्रे कथयति, नन्विह भक्तेः सम्प्रदानत्वं कुतो न स्यात्। एवं खलु। विषयतासम्बन्धेन भक्तेः अपि प्रीत्याश्रयत्वात् इत्यतः, नाम भक्तेः अपि प्रीत्याश्रयत्वं वर्तते खलु विषयतासम्बन्धेन। कथयति, इत्यतः हरिनिष्ठप्रीतेर्भक्तिः कर्त्री इति। हरिनिष्ठप्रीतेः भक्तिः कर्त्री, हरौ या प्रीतिः भवति तस्याः प्रीतेः या भक्तिः वर्तते सा भक्तिः अत्र कर्त्री भवति, कर्तृरूपा भवति इति। अतः सा सम्प्रदानत्वं नार्हति, तस्याः अत्र कर्तृत्वमेव वर्तते इति भावः। सम्यक्। अग्रे कथयति, हरेः एव समवायसम्बन्धेन प्रीत्याश्रयतया प्रीयमाणत्वात् भक्तेः कर्त्र्याः उक्तरीत्या प्रीयमाणत्वाभावात् च न सम्प्रदानत्वम् इति भावः। एवं खलु, सम्प्रदानत्वं न भवति। यदि भक्तिः हरिं प्रीणाति, प्रीणयति इत्यादौ तु न भक्तेः सम्प्रदानत्वप्रसक्तिः। तिङा अभिहितत्वात् समवायेन प्रीत्याश्रयत्वाभावाच्च, नाम समवायसम्बन्धं पुरस्कृत्य प्रकृते प्रीत्याश्रयोऽपि नास्ति इति। नापि हरेः, नाम हरेः अपि कथं भक्तिः हरिं प्रीणाति इत्यत्र। एवं हरेः अपि सम्प्रदानत्वम् अत्र न भवति। कुतः? प्रीयमाणः इति कर्मणि शानच प्रयोगबलेन प्रीधातुप्रयोगे रुच्यर्थानाम् इत्यस्य अप्रसक्तेर्विज्ञानात्। प्रीयमाणः इति कर्मणि शानच प्रयोगबलेन प्रीधातुयोगे रुच्यर्थानाम् इत्यस्य अप्रसक्तेः, नाम तत्र रुच्यर्थः नास्ति इति।
अप्रसक्तेः विज्ञानात्। रुच्यर्थानाम् इत्यस्य नाम रुच्यर्थानां प्रीयमाणः इत्यस्य तत्र प्रसक्तिः न भवति इति। अन्यथा प्रीधातुकर्मणः सम्प्रदानत्वे कर्मणि शानचो दौर्लभ्यात् इति। अन्यथा प्रीधातुकर्मणः सम्प्रदानत्वे कर्मणि शानच् प्रत्ययस्य दुर्लभता स्यात्। शानच् प्रत्ययः तत्र कर्मणि न स्यादेव इति उच्यते। इत्यपि उदग्रन्थस्थः विचारः अत्र उक्तः वर्तते। अतः तत्र तत्त्वबोधिनी किं कथयति तत् पश्यन्तु। हरिनिष्ठप्रीतेर्भक्तिः कर्तरि इत्यत्र पश्यन्तु। एतेन अन्यकर्तृकत्वम् इह प्रीत्याश्रय अन्यकर्तृकत्वम् इत्युक्तं भवति। मोदकः पतिति। अस्तु, अग्रे तु प्रत्युदाहरणविचारः वर्तते। अस्तु, व्याख्यायां बहु किमपि पठितं, बहु किमपि श्रुतं। मूलमेव यदि पश्यामः, हरये रोचते भक्तिः इत्यत्र हरिः सम्प्रदानं, चतुर्थी विभक्तिः भवति, भक्तिः कर्तृरूपा वर्तते। तत्र उक्तम् अन्यकर्तृकः अभिलाषः रुचिः भवति। तादृशः अभिलाषः यस्य कर्ता अन्यः कश्चन भवति, एवं खलु, सा रुचिः भवति। तादृशरुच्यर्थकः धातुः रोचते इत्यत्र रुचि इति भवति इति। अन्यः कर्ता यस्य अभिलाषस्य, तर्हि तत्र प्रकृते नाम तत्र उक्तमेव खलु, नाम प्रकृते प्रीत्याश्रयः तु अस्ति हरिः। तदपेक्षया यद् अन्यः वर्तते, अन्यद् वर्तते तत् किं भक्तिः वर्तते। अतः भक्तिकर्तृका एव प्रीतिः इति रुच्यर्थयोगः, एवं खलु। नाम भक्तिकर्तृकः अभिलाषः अत्र रुचिः वर्तते इति भावः। अतः प्रकृते भक्तिः सम्प्रदानत्वं प्राप्तुं न शक्नोति, हरिरेव सम्प्रदानत्वं प्राप्नोति इति। एवं खलु। हरिनिष्ठप्रीतेः भक्तिः कर्त्री, तत् स्पष्टतया अग्रे उक्तं। नाम हरौ या प्रीतिः भवति तस्याः प्रीतेः कर्त्री भक्तिः वर्तते इति। भक्तिः प्रीतिं करोति इति भावः। प्रीतिः नाम तृप्तिः, तर्पणं, प्रियतर्पणे तिङ् प्रत्ययः वर्तते। अतः मूले उक्ताः पङ्क्तीः दृष्ट्वैव यदि समन्वयनाय प्रयतामहे तर्हि अधिकः भ्रमः अत्र न स्यात्। प्रथमतया अत्रत्यं विचारं ये शृण्वन्तः सन्ति तेषाम्। समीचीनम्। अग्रे कथयति, मोदकः पथीति। पृच्छति प्रीयमाणः किम् इति नोच्येत यदि रुच्यर्थानाम् इत्येव यदि सूत्रं स्यात् तर्हि सूत्रार्थः कथं स्यात्? रुच्यर्थानां धातूनां प्रयोगे सम्प्रदानं स्यात् इत्येव अर्थः स्यात्। तर्हि सः प्रीयमाणो वा भवतु, अप्रीयमाणो वा भवतु, यः कोऽपि वा भवतु, सर्वस्यापि सम्प्रदानत्वं तु लप्स्यते एव, एवं खलु। अतः तत्र मोदकः पथिति कथयति, स्पष्टीकरोति। अत्र पथः प्रीयमाणत्वाभावात् न सम्प्रदानत्वमिति भावः। नाम पन्थाः यः भवति सः प्रीयमाणः नास्ति। प्रीयमाणः तु कः वर्तते? देवदत्त एव। अतः तस्यैव सम्प्रदानत्वं भवति। यदि तु रुच्यर्थानाम् इति नैव प्रीयमाणः इति नोच्येत तर्हि प्रीयमाणः यः नास्ति पन्थाः तस्यापि सम्प्रदानत्वं स्यात्। तस्यापि तत्र तर्हि नाम सम्प्रदानत्वात् चतुर्थी विभक्तिः स्यात्। एवञ्च देवदत्ताय रोचते मोदकः पथे इति पथिन् शब्दस्य चतुर्थी विभक्तिः तत्र स्यात्, अनिष्टं रूपं स्यात्, एवं खलु।
इति अस्ति कश्चन विशेषः अत्र। समीचीनं। ततः अग्रे एतत् सूत्रगतः एतावानेव विशेषः अत्र भवति। उद्ग्रन्थेषु अत्र इतोपि महान्तः विचाराः सन्ति। तेषु एव केचन विचाराः व्याख्यात्रापि स्पृष्टाः। तदर्थम् उद्ग्रन्थाः एव द्रष्टव्याः। सम्यक्। अधुना वयं सम्प्रदानसंज्ञाविधायकम् अग्रिमं सूत्रं पठामः। कर्मणा यमभिप्रेति सम्प्रदानमिति एकं पठितं। तदनन्तरं रुच्यर्थानां प्रीयमाणः इति द्वितीयम्। इदानीम् अग्रिमं तृतीयं सूत्रं पठनीयं वर्तते। सम्प्रदानसंज्ञाविधायकं सूत्रं वर्तते एवम्। पुनः वदामि। श्लाघ्नुंस्थाशपां नीप्स्यमानः इत्यस्ति। सूत्रस्य पदच्छेदः तु द्रष्टव्यः। तत्र श्लाघनुंस्थाशपाम् इति षष्ठीविभक्तेः बहुवचनान्तं रूपं वर्तते। नीप्स्यमानः इति प्रथमाविभक्तेः एकवचनान्तं रूपं वर्तते। कारके इति अधिकारः च वर्तते। ततः तत्र कर्मणायमभिप्रैति सम्प्रदानम् इत्यतः सम्प्रदानमित्यपि अनुवर्तते। सम्यक्। किं कथयति व्याख्याता पश्यामः। श्लाघ्रकत्थने तिङन्तेषु पठिष्यते धातुः। ह्नुम् अपनयने अयमपि अग्रे पठिष्यते धातुः। ष्ठागतिनिवृत्तौ शप उपालम्भे येषां द्वन्द्वः येषां द्वन्द्वः वर्तते। इतरेतरयोगद्वन्द्वः वर्तते। श्लाघनुंस्थाशपाम् इत्यत्र श्लाघश्च ह्नुञ्च स्थाश्च शप्च श्लाघनुंस्थाशपः तेषां श्लाघनुंस्थाशपां नीप्स्यमानः। व्याख्याता कथयति शपाम् इत्यनन्तरं प्रयोगे इत्यध्याः एतेषां धातूनां प्रयोगे सति अथवा एतैः धातुभिः प्रयोगे सति एवं खलु। तत्र शपाम् इत्यनन्तरं प्रयोग इत्यध्याहार्यम् अग्रे कथयति श्लाघादीनां स्तुत्यादिना बोधनम् अर्थः। श्लाघादीनां स्तुत्यादिना बोधनम् अर्थः भवति। नीप्स्यमानः इति लिङ्गात्। श्लाघादयः ये धातवः अत्र प्रयुक्ताः वर्तन्ते तेषां बोधनम् इत्यर्थो भवति। तम् अर्थमादाय कञ्चन विशिष्टं बोधनम् अत्र भवति। कुतः नीप्स्यमानः इति एतदुक्तम् अतः। कथयति ज्ञापनवाचिनः ज्ञपेः सन्नन्तात् कर्मणि शानच् नीप्स्यमानः इत्यत्र प्रकृतिप्रत्ययं कथयति। एवं खलु। ज्ञापनवाचकः ज्ञपधातुः भवति। तस्मात् सन्नन्तात् कर्मणि शानच् प्रत्ययः विधीयते। आप्नुप्रधामीत् इत्यादिना इत्यनन्तरम् ईत् इति आदेशः भवति। तद् सन्नन्तप्रक्रियायाम् अस्माभिः अग्रे पठिष्यते विस्तरेण। सम्यक्। कर्मणि शानच् इत्युक्तम्। तदाह येषां प्रयोग इत्यादिना इति सूत्रार्थः अवलोकनीयः मूले। येषां प्रयोगे बोधयितुम् इष्टः सम्प्रदानं स्यात्। एतेषां प्रयोगे बोधयितुम् इष्टः यः भवति सः सम्प्रदानसंज्ञकः भवति। उदाहरणेन इतोपि स्पष्टं भविष्यति। गोपी स्मरात् इति अस्ति खलु। तद्द्रष्टव्यम्। गोपी स्मरात्
कृष्णाय श्लाघते हनुते तिष्ठते शपते वा इति। एवं खलु। गोपी या वर्तते, या गोपी वर्तते सा स्मरात्, स्मरः नाम कामः, कामवशात्, वासनावशात् तत्र कृष्णं तत्र बोधयन्ती वर्तते। ज्ञीप्स्यमानः अत्र कृष्णः वर्तते। व्याख्याता कथयति मन्मथपीडावशात्, नाम कामपीडा वर्तते, कामपीडा तां बाधमाना वर्तते। गोपी आत्मस्तुत्या विरहवेदनां कृष्णं बोधयति इत्यर्थः। आत्मस्तुत्या, आत्मनः स्तुत्या कृष्णं प्रति विरहवेदनां बोधयन्ती अस्ति। कृष्णस्यैव स्तुत्यत्वे तु द्वितीया इत्येव आहुः। नाम कृष्णस्य स्तुतिः नास्ति, आत्मनः स्तुतिः वर्तते। भोः कामपीडिता अस्मि अहम् इति वदति। श्लाघते नाम तस्य प्रशंसनं कुर्वती वर्तते वा, कञ्चन विषयमादाय श्लाघ्र कत्थनं प्रशंसा, कत्थप्रशंसायाम् एवं खलु। हनुते कथयति सपत्न्यपनमेन किमुक्तं, सपत्नी अपनयनेन एवं सपत्न्यपनयनेन स्वाशयं कृष्णं बोधयति इत्यर्थः। सपत्नी समानः पतिः यस्याः सा सपत्नी एवं खलु इत्यपि व्युत्पत्तिः भवति खलु। समानः पतिः, एकः एव पतिः यस्याः सपत्नी। सपत्न्यपनयनेन, सपत्न्याः अपनयनं कृत्वा स्वाशयं कृष्णं बोधयति, स्वाशयं कृष्णं बोधयन्ती अस्ति। अपनयने इति धातुः खलु, अतः अयमर्थः। सपत्नी नाम अपरापि कृष्णस्य तत्र काचित् पत्नी स्यात्, तां पत्नीम् अपाकृत्य स्वकीयम् आशयं, नाम अहं कामपीडिता अस्मि, अहं स्मरपीडिता अस्मि, अतः तादृशं स्वाशयं बोधयति। तिष्ठते, गोपी स्मरात् कृष्णाय तिष्ठते। अग्रिमः धातुः कः अस्ति, श्लाघ धातोः उदाहरणं दृष्टं, हनुमः धातोः उदाहरणं दृष्टम्, अग्रे स्था धातुः अस्ति, तस्य उदाहरणं तत् एकेन वाक्येनैव सर्वाणि उदाहरणानि दृष्टानि उक्तानि वर्तन्ते। तिष्ठते नाम गोपी स्मरात् कृष्णाय तिष्ठते। कथयति गन्तव्यम् इत्युक्ते अपि स्थित्या स्वाशयं कृष्णं बोधयति इत्यर्थः इति। गन्तव्यं, परन्तु स्मरपीडिता वर्तते, कामपीडिता वर्तते, अतः स्वाशयं नाम कामपीडिता अस्मि, किमपि करोतु, अतः स्वकीयम् आशयं कृष्णं बोधयन्ती अस्ति। कथयति प्रकाशनस्थेयाख्ययोश्च इत्यात्मनेपदं नाम स्था धातोः आत्मनेपदविधानम् एतेन सूत्रेण भवति, तत् अग्रे पठिष्यते। अग्रे शपते, शपधातुः अस्ति अन्तिमः, गोपी स्मरात् कृष्णाय शपते। व्याख्याता कथयति उपारम्भेन स्वाशयं कृष्णं बोधयति इत्यर्थः। उपारम्भेन अतः निन्दापूर्वकतिरस्कारः भवति उपारम्भः। धूर्त लम्पट मम न शृणोति, मम कामपीडां कामवेदनां न वारयति इति एवं रीत्या कृष्णं प्रति स्वाशयं बोधयन्ती अस्ति। तर्हि पश्यन्तु, एतादृशानि उदाहरणानि अत्र प्रदत्तानि वर्तन्ते। पौराणिकेन भट्टोजिदीक्षितेन यत्र अस्माकं महापुरुषे भगवति श्रीकृष्णे एतादृशाः आक्षेपाः, लाञ्छनात्मकाः आक्षेपाः एतेषां पुराणानां कारणेन स्थापिताः भवन्ति। काशिकां पश्यन्ति चेत् तत्र उदाहरणानि कीदृशानि भवन्ति। देवदत्ताय श्लाघते,
देवदत्ताय हनुते यज्ञदत्ताय हनुते देवदत्ताय तिष्ठति यज्ञदत्ताय तिष्ठते एतादृशानि काशिकायां निर्दुष्टानि उदाहरणानि सन्ति दत्तानि। अतः एतादृशानि उदाहरणानि सर्वाणि अपि पुराणानां कारणेन वर्तन्ते। यतोहि भवन्तः भागवतपुराणं पश्यन्तु, ब्रह्मवैवर्तपुराणं वा पश्यन्तु, उद्घाट्य पश्यन्तु, तत्र अतीव दुष्टं चरित्रणं कृतं वर्तते। तत्र केचन वदन्ति अत्र समन्वयनं कर्तुं शक्यते, परन्तु समन्वयनं नास्ति, बहुनिष्ठमस्ति। उदाहरणाय अहं वदामि, ब्रह्मवैवर्तपुराणे भवन्तः 270तमे अध्याये 54तमात् श्लोकात् आरभ्य 59तमं श्लोकं यावत् पश्यन्ति यदि, तत्र एवमस्ति, पश्यन्तु, तत्र कुब्जया सह श्रीकृष्णेन अतीव तत्र तादृशः व्यवहारः कृतः यः अस्माभिः कदापि नाङ्गीकर्तुं शक्यते, न च तद् प्रामाण्येन स्वीकर्तुं शक्यते। तत्रत्यान् श्लोकान् पठामि। गत्वा ददर्श कुब्जां तां रत्नतल्पे च निद्रिताम् दासीगणैः परिवृतां सुन्दरीं कमलामिव बोधयामास तां कृष्णो न दासीश्चापि निद्रिताः तामुवाच जगन्नाथो जगन्नाथप्रियां सतीं त्यज निद्रां महाभागे शृङ्गारं देहि सुन्दरी। अधुना सुखसंभोगं कृत्वा गच्छ ममालयं सुदुर्लभं च गोलोकं जरामृत्युहरं परम् इत्युक्त्वा श्रीनिवासश्च कृत्वा तामेव वक्षसि नग्नाञ्चकार शृङ्गारं चुम्बनं चापि कामुकीम्। एवं रीत्या कथं दुष्टं विवरणं कृतम् अस्ति। अस्माकं श्रीकृष्णः एतादृशः नासीत्। भागवते पश्यन्तु, नद्याः पुलिनमाविश्य गोपीभिर्हिमवालुकं जुष्टं तत्तरलानन्दिकुमुदामोदवायुना बहुप्रसारपरिरम्भ करालकोरुनीविस्तन आलभन नर्म नखाग्रपातैः श्वेलयावलोकहसितैः वज्रसुन्दरीणाम् उत्तम्भन नृतिपतिं रमयाञ्चकार। एतादृशं सर्वम् अतीव दुष्टं विवरणं यत् पुराणेषु उक्तं वर्तते, तदेव पुराणाभिमानिना दीक्षितेन अत्र उदाहरणानि तानि स्वीकृत्य प्रदत्तानि सन्ति। अस्माकं श्रीकृष्णः योगी आसीत्, जितेन्द्रियः आसीत्, महान् आत्मा, महान् पुरुषः आसीत्। सः एतादृशः कुत्सित् कर्मवान् भवितुं नार्हति। अतः दीक्षितेन अथवा अन्यत्र वा ग्रन्थेषु एतादृशानि उदाहरणानि यानि दृश्यन्ते, तानि अस्तु स्वीकर्तुं शक्यते, पठितुं क्लेशो नास्ति, परन्तु तथैव प्रवृत्तमासीत् अथवा तथा अस्माकं श्रीकृष्णः आसीत् एतादृशी बुद्धिः कदापि अस्माभिः न स्थापनीया इति अस्माकं मतं। यद्यपि ते महान्तः पौराणिकाः अपि तादृशाः बहवः सन्ति ये एतत् सर्वं धर्मं स्वीकुर्वन्ति। ते किं कथयन्ति, नैव श्रीकृष्णस्तु ईश्वरः खलु, सः यदिच्छति तत् कुर्यात्, सः इच्छति चेत् यया कया सः अपि सम्भोगं कुर्यात्, वृद्धां कुब्जामपि युवतीं कृत्वा तां तस्याः उपभोगं कृत्वा तां स्वर्गं प्रेषयेत्। राधया सह च तथा अतीव दुष्टं आचारं कुर्यात्, तस्य सः पत्नीमान्। अतः तत्सर्वं सुतरां नाङ्गीकर्तुं शक्यते इति न केवलं मयि उच्यते, बहवः जनाः एतादृशान् विषयान् सुतराम् अस्माकं श्रीकृष्णस्य विषये नाङ्गीकुर्वन्ति इति। भवतु, प्रसङ्गवशादुक्तं, भवन्तः एतादृशस्थलेषु यत्र एतादृशेषु उदाहरणेषु रुचिर्न भवति इत्यस्ति। अतः काशिकायां विद्यमानानि उदाहरणानि अपि अत्र द्रष्टुं शक्यन्ते। तदेव सर्वस्मादपि ग्रन्थात्
न ग्रन्थे विद्यमानं सर्वं पठनीयं, परन्तु आचारे व्यवहारे अथवा किं ग्राह्यं किम् अग्राह्यम् अस्ति इत्यादिकं सर्वम् अस्माभिः बुद्ध्या विचार्य एव तत्र निर्णेतव्यं। सम्यक्। ततः अस्तु, अग्रे किं कथयति? प्रत्युदाहरणं वर्तते। ञीप्स्यमानः किं देवदत्ताय श्लाघते पथि इति। अत्रापि ञीप्स्यमानः देवदत्तः वर्तते, न तु पन्थाः। अतः पन्थाः सम्प्रदानं न भवति। अतः सम्प्रदानाभावात् चतुर्थी विभक्तिः अपि तत्र न भवति। ञीप्स्यमानः इति यदि नोच्येत तर्हि श्लाघनं स्थाश्वाम् इत्येव यदि उच्येत तर्हि देवदत्तोऽपि सम्प्रदानसंज्ञकः स्यात्, पन्थाः अपि सम्प्रदानसंज्ञकः स्यात्, उभयत्र चतुर्थी स्यात्। देवदत्ताय श्लाघते पथे इति अनिष्टं रूपं स्यात्। रूपं तु देवदत्ताय श्लाघते पथि इत्येव अस्य वाक्यस्य अपेक्षितम्। सम्यक् इत्यस्ति। इति कश्चन विशेषः अत्र उक्तः। अस्मिन् सूत्रे च एतावान् विशेषः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति धारेरुत्तमर्णः इति। तत्र धारेः इति एकं पदं भवति। पदमिदं षष्ठ्यन्तं वर्तते। षष्ठीविभक्तेः एकवचनान्तं भवति। ततश्च उत्तमर्णः, उत्तमं ऋणं यस्य सः उत्तमर्णः इत्यस्ति। कारके इति अधिकारः अत्र अन्तर्भवति। ततश्च कर्मणा यमभिप्रैति सम्प्रदानम् इति सूत्राच्च अत्र सम्प्रदानम् इत्यनुवर्तते। तत्र नाम सूत्रार्थः द्रष्टव्यः। व्याख्याता किं कथयति द्रष्टव्यं। धारेः इत्यनन्तरं प्रयोगे इत्यध्याहारः, प्रयोगे इत्यस्य अध्याहारः कर्तव्यः। ततः धृङ् अवस्थाने, व्याख्याता कथयति धृङ् अवस्थाने इत्यस्य हेतुमण्यन्तस्य, नाम हेतुमति च इत्यनेन प्रेरणार्थेन निच् प्रत्ययः अत्र वर्तते। हेतुमण्यन्तस्य धारेः इति निर्देशः। धृ इति धातुः, धृङ् इत्यस्य किम् अवशिष्यते? धृ। तस्मात् प्रत्ययः कः क्रियते अत्र? णिच्। तस्य किम् अवशिष्यते? इ। अचञ् इत्यनेन ऋ वर्णस्य स्थाने वृद्धिः भवति। स च वृद्धिवर्णः रपरसन् प्रवर्तते। धार इ, धारि इति भवति। तदाह धारयतेरित्यादिना उक्तमेव खलु मूले धारयतेः प्रयोगे ण्यन्तः यः धृधातुः वर्तते धारि इति, तस्य प्रयोगे उत्तमर्णः उक्तसंज्ञः स्यात्। उत्तमर्णः यः भवति सः उक्तसंज्ञा नाम सम्प्रदानसंज्ञः भवति इति भावः। सम्प्रदानमित्यनुवर्तित्युक्तं खलु। इदानीं तत्र किं नाम ऋणं, कः नाम उत्तमर्णः, कश्च नाम अधमर्णः इति द्रष्टव्यं। तद्व्याख्याता कथयन् अस्ति। यतोहि सूत्रे उक्तानां पदानाम् अर्थः यदि न ज्ञातः स्यात् तर्हि तत्र उदाहरणे कथं सूत्रस्य प्रवृत्तिः इति अपि स्पष्टता पूर्णतया न स्यात्। सम्यक् कथयति। अन्यस्वामिकं द्रव्यम्, अन्यः स्वामी यस्य, तत् अन्यस्वामिकं किं द्रव्यम्, अन्यस्वामिकं द्रव्यं नियतकाले पुनः अर्पणबुद्ध्या गृहीतं
ऋणम् इत्युच्यते। अर्पणीयमस्ति तादृशं द्रव्यं गृहीतं यदि तद् ऋणम् इत्युच्यते। कथयति तत्र ऋणस्य ग्रहीता अधमर्णः। नाम अहम् अस्मि, यदि ऋणं स्वीकरोमि तर्हि अहम् अधमर्णः अस्मि। ऋणस्य अर्पयिता धनस्वामी उत्तमर्णः। यः ऋणस्य अर्पणं करोति सः उत्तमर्णः भवति। कथयति प्रतिमासम् अशीतिभागादिवृद्ध्या उत्तमम् अधिकतां प्राप्तं ऋणं यस्य इति विग्रहः। उत्तमशब्दः तत्र अधिकपर्यायः। प्रतिमासम् अशीतिभागादिवृद्ध्या उत्तमम् अधिकतां प्राप्तं ऋणं यस्य स उत्तमर्णः। नाम तेन प्रतिमासं तत्र वृद्धिः भवति, अतः सः तु अधिकं प्राप्स्यति, अतः सः उत्तमर्णः वर्तते। तत्र श्रेष्ठः अर्थः उत्तमशब्दस्य नास्ति, अधिकार्थः वर्तते। सम्यक्। तर्हि अधमर्णः कः उत्तमर्णः कः इति ज्ञातं खलु। उत्तमर्णः सम्प्रदानसंज्ञकः भवति धारयतेः प्रयोगे इति सूत्रार्थः। इदानीं सूत्रार्थः अवगतश्चेत् उदाहरणे अपि तथा महान् क्लेशो न भविष्यति। सम्यक्। तत्र कथयति भक्तायेति। मूले अवलोकनीयं भक्ताय धारयति मोक्षं हरिः। हरिः भक्ताय मोक्षं धारयति। कथयति भक्तिसम्बन्धी यः मोक्षः अपरिमितनित्यसुखविशेषः तं धारयति। धरते मोक्षः अवतिष्ठते इत्यर्थः। तं प्रेरयति धारयति अवस्थापयति इति यावत् एवं खलु। तर्हि अत्र भक्तः यः अस्ति सः उत्तमर्णः वर्तते, अधमर्णः तु हरिः वर्तते। एवं खलु। नाम तर्हि कथम् उत्तमर्णः भक्तः? अपि च हरिः तस्मात् किं ऋणं स्वीकृतवान् इत्येतत् भक्तिरूपं ऋणं हरिः स्वीकृतवान् अस्ति। स किञ्चित् स्वीकृतवान् चेदपि हरिः नाम ईश्वरः चेदपि तस्य कृते तस्य अशीतिगुणाधिक्यम् अथवा ततोपि अधिकं बहु किमपि ददाति। अतः भक्तः अत्र उत्तमर्णः वर्तते, हरिः अधमर्णः वर्तते। धारी इति धातोः प्रयोगोऽपि वर्तते। अतः भक्तः अत्र उत्तमर्णः वर्तते, सम्प्रदानत्वं भवति। धारयति अर्थात् प्रेरयति, तत्र तं प्रेरयति नाम धारयति अथवा अवस्थापयति। तत्र हरिः यः वर्तते सः भक्तस्य कृते मोक्षधारणं कारयति इति भावः। नाम ईश्वरोऽपि अधमर्णत्वं भजते यदि कोऽपि श्रद्धया भक्तिभावं भजते इति। तत्र पौराणिकानां किञ्चन उद्धरणं यच्छन्नस्ति अस्मिन् विषये। कथयति व्याख्याता पूजयन् हि भक्तिः तुलसीदलादिद्रव्यं प्रयच्छति। पूजयन् हि भक्तः यः वर्तते सः पूजां कुर्वन् तुलसीदलादिद्रव्यं प्रयच्छति। नाम भगवतः कृते तुलसीदलादिद्रव्यं प्रयच्छति। तच्च गृह्णन् तुष्टः हरिः। नाम हरिः अस्माकं पुरतः यदि उपविष्टः सः हरिः ईश्वरः। ईश्वरश्च नाम लौकिकः ईश्वरः अपि अत्र भवितुम् अर्हति। लौकिकः ईश्वरः चेत् तस्य कृते तुलसीदलादिकं सर्वं समर्प्यते। यथा ईश्वरः राज्ञः कृते अपि ईश्वरः उच्यते। स्वामिनः अपि नाम ईश्वरः भवति। सः यदा आगच्छति तस्य शुश्रूषां कुर्मः, तुलसीदलादिकं द्रव्यं सर्वं तस्मै वयं दद्मः। अतः सः तुष्टः सन् तत्र तस्य कृते भक्ताय बहु किमपि ददाति। एवमेव पौराणिके वाङ्मये मूर्तिपूजाप्रसङ्गे विग्रहरूपाय हरेः कृते भक्तः, मूर्तिपूजकः भक्तः तस्य कृते तुलसीदलादिकं समर्पयति।
हरिस्तु तस्य कृते मोक्षं ददाति इति कथयति। अतः हरिः तत् प्रदत्त इति अस्ति, दकारः मध्ये स्थापनीयः। प्रदत्तद्रव्यं मोक्षदानेन निष्क्रीणाति, मोक्षदानेन अपाकरोति, तस्मै मोक्षमेव ददाति। क्व तुलसीदलं क्व च मोक्षः इति पौराणिकाः कथयन्ति भोः इति कथयति। तदेव कथयति, तदाहुः पौराणिकाः तोयं वा पत्रं वा यद्वा किञ्चित् समर्पितं भक्त्या तदृणं मत्वा देवः निःश्रेयसमेव निष्क्रयं मनुते। यत्किमपि दद्मः वयं देवस्य कृते, सः तु साक्षात् निःश्रेयसम् अर्थात् मोक्षमेव ददाति इति भावः। मोक्षस्यैव निष्क्रयणं करोति इति पौराणिकानाम् अवधारणा। अत्र अन्यानि अपि उदाहरणानि भवितुम् अर्हन्ति। यतोहि तत्र समानमेव उदाहरणम्, एकमेव उदाहरणं प्रतिसूत्रं भवति इति तु नास्ति खलु। काशिकायां पश्यन्तु, देवदत्ताय शतं धारयति, यज्ञदत्ताय शतं धारयति इति अस्ति विषयः। अतः पुराणाभिमानिना भक्ताय धारयति मोक्षं हरिः इति अत्र उक्तं, परन्तु तस्य वैदिकी अपि अवधारणा अस्माभिः कर्तुं शक्यते। ईश्वरः यः वर्तते, वयं तस्य कृते भक्तिभावं स्थापयामः। ईश्वरस्य कृते तुलसीदलादिकमिति सर्वं नापेक्षितं, सा तु पौराणिकी अवधारणा। भक्तिभावः, अस्माकं निर्दुष्टः व्यवहारः, शुद्धान्तकरणपरकः व्यवहारः यदि अस्ति, धर्ममार्गे वयं स्मः, ईश्वरस्य चिन्तनं मननं कुर्वन्तः, कर्माणि कुर्वन्तः यदि स्मः, तर्हि नूनमेव तत्र अस्माकं कृते ईश्वरः अस्माभिः यावत् न चिन्तितम् अपि भवति, ततोपि अधिकमेव सर्वदा ददाति। सम्यक् कथयति व्याख्याता। तथा चात्र भक्तस्य ऋणदातृत्वेन उत्तमऋणत्वात् सम्प्रदानत्वं सम्बन्धषष्ठ्यपवादः। भक्तस्य ऋणदातृत्वेन उत्तमऋणत्वात्, एवं खलु, भक्तः अत्र उत्तमऋणभूतः वर्तते इति। यदि ऋणदाता अस्ति सः, तेन ऋणं दत्तं वर्तते, कस्य कृते? हरेः कृते। किं ऋणं? भक्तिरूपं ऋणम्। अतः तस्य उत्तमऋणत्वात् सम्प्रदानत्वं भवति। अतः सम्बन्धषष्ठ्यपवादः, नाम अत्र सम्बन्धे षष्ठी प्राप्ता भवेत्। सम्बन्धषष्ठिप्रकरणं तु अग्रे विस्तरेण पठनीयं वर्तते, परन्तु तां प्रबाध्य प्रकृतिसम्प्रदानत्वम् उच्यते। धारि इति णिजन्तधातोः प्रयोगे एव इति भावः। सम्यक् इति अस्ति कश्चन विशेषः एतत् सूत्रगतः। अधुना वयम् अग्रिमं सूत्रं पठामः। तत्र अग्रे सूत्रं भवति एवं, स्पृहेरीप्सितः इति। तत्र स्पृहेः इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। इकानिर्देशः अस्ति अत्र। ईप्सितः इति प्रथमान्तं पदं भवति। आप् इति धातोः क्तान्तं पदमिदं भवति, ईप्सितः। कर्मणायमभिप्रैति सम्प्रदानमित्यतः सम्प्रदानमित्यनुवर्तते, कारके इति अधिकारस्तु अस्ति एव। व्याख्याता किं कथयति पश्यामः। स्पृह ईप्सायां चुरादौ अदन्तः, नाम अदन्तः धातुः अस्ति एषः। ततः स्वार्थे णिचि, नाम स्वार्थे सत्यापपाशरूपवेण इत्यादिना स्वार्थे णिच् प्रत्ययो भवति। अल्लोपस्य स्थानिवत्वात्, नाम अल्लोपः स्पृह इत्यत्र हकारात् परतः अकारः वर्तते खलु, तस्य लोपः भवति अत्र, अतो लोपः इत्यनेन। स्थानिवत्वात् लघुपदगुणाभावे स्पृही शब्दात्, षष्ठी एकवचनम्। इकानिर्देशः नास्ति, क्षन्तव्यः। तत्र स्वार्थनिजन्तः एव स्पृही इति धातुः पठितः वर्तते। तस्य षष्ठ्येकवचनं, नाम इ इति श्रूयते। स्पृही इत्यत्र
यः इ इति श्रूयते सः वस्तुतः णिच् इत्येव। अग्रे कथयति प्रयोगे इत्यध्याहार्यं, नाम प्रयोगे इत्यस्य अध्याहारः अत्र कर्तव्यः इति भावः। एवं खलु तदाह स्पृहयतेरित्यादिना इति। तत्र उदाह्रियते, आदौ सूत्रार्थः उच्यते। स्पृहयतेः प्रयोगे इष्टः सम्प्रदानं स्यात्। स्पृहयतेः योगे यः इष्टः भवति तस्य सम्प्रदानसंज्ञा भवति, सम्प्रदानत्वं भवति, सम्प्रदानं भवति तद् इति। उदाहरणे इतोपि विषयः स्पष्टः भविष्यति। व्याख्याता नैव उदाहरणविषये व्याख्यात्रा नोच्यमानं वर्तते। उदाहरणम् अस्माभिः द्रष्टव्यं। किमुच्यते? पुष्पेभ्यः स्पृहयति इत्युच्यते। तत्र स्पृहयति, स्पृहि ईप्सायाम् इत्यस्ति खलु। स्पृहयति इति स्पृहि धातुना योगः कृतः वर्तते। इष्टः कः अथवा इष्टानि कानि? पुष्पाणि। अतः पुष्पाणि अत्र सम्प्रदानसंज्ञकानि भवन्ति। अतः सम्प्रदाने चतुर्थी विभक्तिः भवति। अतः पुष्पेभ्यः इत्युच्यते। सम्यक्। ततः अग्रे कथयति ननु पुष्पेभ्यः स्पृहयति इत्येव स्यात्, न तु पुष्पाणि स्पृहयति इत्यपि। उभयं त्विष्यते, नाम प्रयोगद्वयमपि इष्यते। पुष्पेभ्यः स्पृहयति इत्यपि अपेक्षते, पुष्पाणि स्पृहयति इत्यपि अपेक्षते। तदेव उभयं त्विष्यते। तत्राह ईप्सितमात्र इति। ईप्सितमात्रे इयं संज्ञा। का संज्ञा? सम्प्रदानसंज्ञा। ईप्सितमात्रे एव। यदा तु ईप्सितत्वस्यापि न विवक्षा, किन्तु विषयतामात्रविवक्षा, तदा पुष्पाणां स्पृहयति इति साधु। सम्यक्। नैव ईप्सितमात्र इति आदौ मूले पश्यामः। प्रकर्षविवक्षायां तु ईप्सिततमत्वविवक्षायां तु परत्वात् कर्मसंज्ञा, नाम पुष्पाणां कर्मसंज्ञा एव भवति। अतः पुष्पाणि स्पृहयति अर्थात् अतिशयेन स्पृहयति इति भावः। एवं खलु इति अत्र वर्तते कश्चन विशेषः। एवं खलु अग्रे कथयति यदा तु ईप्सितत्वस्यापि न विवक्षा, ईप्सितत्वस्यापि विवक्षा न भवति, किन्तु विषयतामात्रविवक्षा, विषयतामात्रमेव तत्र उच्यते। तदा पुष्पाणां स्पृहयति इति साधु। एवं खलु इति तत्र तदेव सम्बन्धषष्ठ्या निर्वाहः क्रियते, तावदेव इति उक्त्वा ततः कथयति अग्रे कुमार्य इव कान्तस्य त्रस्यन्ति स्पृहयन्ति च इत्यादिदर्शनात्। अत्र पश्यन्तु, अत्र कान्तस्य इति षष्ठी वर्तते, तर्हि अत्र विषयतामात्रविवक्षा वर्तते। विषयमात्रं यत्र विवक्ष्यते, किमपि ईप्सितत्वं वा ईप्सिततमत्वं वा इत्यादिकं किमपि नास्ति, तत्र षष्ठी अपि भवति इति भावः। कथयति वाक्यपदीये तु स्पृहयति योगे कर्मसंज्ञायाः शेषषष्ठ्याश्च अयमपवादः इति स्थितं। हेराराजोऽप्येवं, वाक्यपदीयस्य ग्रन्थस्य व्याख्याता हेराराजः सोऽपि एवमेव कथयति। तन्मते पुष्पाणि स्पृहयति, पुष्पाणां स्पृहयति इत्यादि असाध्वेव इत्यन्यत्र विस्तरः, नाम इति प्रयोगाः एते असाधुभूताः एव, न युज्यन्ते। परन्तु नाम हेराराजमते, परन्तु अत्र दीक्षितेन साधितं वर्तते। भाष्यप्रामाण्यं तु किम् अस्ति इत्येतदर्थं तु महाभाष्यमेव सकृत् द्रष्टव्यम्। समीचीनम् इति एतत् सूत्रगतः विशेषः कश्चन भवति।
अधुना अग्रिमं सूत्रं पश्यामः। व्याख्याता कथयति क्रुधद्रुह क्रुधार्थानामिति मूले द्रष्टव्यं। मूले किं कथयति, मूले सूत्रं कथमस्ति, क्रुधद्रुहेर्ष्यासूयार्थानां प्रतिकोपः इति। तत्र क्रुधश्च द्रुहश्च ईर्ष्या च असूया च। क्रुधद्रुहेर्ष्यासूयाः क्रुधद्रुहेर्ष्यासूयाः अर्थाः येषां ते क्रुधद्रुहेर्ष्यासूयार्थाः तेषां क्रुधद्रुहेर्ष्यासूयार्थानाम् इति इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिसमासः अत्र भवति। आम्, यं प्रतिकोपः प्रतीति अस्ति, अतः तद्योगे द्वितीया विभक्तिः भवति। अभितः परितः समया निकषाः प्रतियोगेऽपि इति पूर्वं पठितमेव खलु, एवं किल। तर्हि तत्र कारके इति अधिकारे इदं सूत्रं भवति। कर्मणा यमभिप्रैति स सम्प्रदानम् इत्यस्मात् सूत्रात् सम्प्रदानम् इत्यनुवर्तते। सम्यक्। अतः प्रकृते तत्र एवं रीत्या नाम सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति क्रुधाद्यर्थानां, मूले पश्यन्तु, क्रुधाद्यर्थानां प्रयोगे यं प्रतिकोपः सः उक्तसंज्ञः स्यात्। उक्तसंज्ञः स्यात् नाम सम्प्रदानसंज्ञः स्यात् इति भावः। कथयति क्रुधः क्रोधे, द्रुहद्रोहे। वस्तुतः द्रुहधातुः जिघांसायां भवति, परन्तु द्रोहार्थे अपि स्यात् कदाचित्। ष्यन्विकरणौ नाम दैवादिकौ एतौ धातुः स्तः। ईर्ष्यायां शब्विकरणः अर्थात् बुहादिप्रकरणस्थः अयं धातुः वर्तते। असून्य उपतापे कण्ड्वादिभ्यो यक् नाम कण्ड्वादिगणे अयं धातुः पठितः असून्य उपतापे। तर्हि क्रुधद्रुहेर्ष्यासूया एते पठिताः खलु, एते सूयार्थाः। कथयति येषाम् अर्थाः एव अर्थाः येषामिति विग्रहः। येषाम् अर्थाः एव अर्थाः एतेन एवं विग्रहः कृतः वर्तते। येषां धातूनां ते धातवः अत्र ग्राह्याः। तेषां योगे यं प्रतिकोपः भवति तस्यापि सम्प्रदानत्वं भवति इति भावः। सम्यक् उदाह्रियते। किं हरये क्रुध्यति, दृश्यति, ईर्ष्यति, असूयति वा। एकेनैव वाक्येन सर्वाणि अपि उदाहरणानि उक्तानि। कः कर्ता कः, तत्र व्याख्याता कथयति रावणादिरिति शेषः। एवं खलु, नाम रावणादिः कश्चन दुष्टः जनः हरये कुप्यति, नाम हरिं प्रति कोपं करोति, हरिं प्रति द्रोहं करोति, ईर्षां करोति, असूयां करोति। एतेषु सर्वेषु अपि कोपः सन्निहितः वर्तते। क्रोधः कोपजन्यः, द्रोहः अपि कोपजन्यः, ईर्षा अपि कोपजन्या, असूया अपि कोपजन्या भवति। अतः यं प्रतिकोपः इत्युक्तम्। अतः एव सर्वस्यापि अर्थः लिखितः हरिविषयकं कोपं करोति इत्यर्थः। कथयति घातेच्छा समनियतः चित्तवृत्तिविशेषः कोपः। घातेच्छा समनियतः घातेच्छा तुल्यः एव चित्तवृत्तिविशेषः कोपः भवति। कस्यचित् मारणमेव कुर्मः इति वत् अन्तः कोपः भवति। अकर्मकत्वात् षष्ठी प्राप्ता, नाम षष्ठी प्राप्यते परन्तु सा तस्याः बाधः अत्र क्रियते इति भावः। सम्यक्। इति कश्चन विशेषः येषु उदाहरणेषु भवति। अत्र तत्र नाम प्रत्युदाहरणविचारः, अन्ये च विचाराः अपि अत्र कर्तव्याः वर्तन्ते। अपि च दृश्यति, ईर्ष्यति इत्यत्र क्रमशः इतोपि शाब्दबोधं कथयिष्यति, नाम बोधप्रकारं कथयिष्यति व्याख्याता। तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः।
अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 22तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।